प्रविश्यतु महारण्यम् प्रविश्यतु महारण्यम् प्रविश्यतु महारण्यम् रामो राजीवलोचनः रामो राजीवलोचनः रामो राजीवलोचनः विराधं राक्षसं हत्वा विराधं राक्षसं हत्वा विराधं राक्षसं हत्वा शरभङ्गं ददर्शः शरभङ्गं ददर्शः शरभङ्गं ददर्शः सुतीक्ष्णं चाप्यगस्त्यं च सुतीक्ष्णं चाप्यगस्त्यं च सुतीक्ष्णं चाप्यगस्त्यं च अगस्त्यभ्रातरं तथा अगस्त्यभ्रातरं तथा अगस्त्यभ्रातरं तथा अगस्त्यवचनाच्चैव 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 जग्राहैन्द्रं शरासनं जग्राहैन्द्रं शरासनं जग्राहैन्द्रं शरासनं खड्गं च परमप्रीतः खड्गं च परमप्रीतः खड्गं च परमप्रीतः तूणीचाक्षयसायकौ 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 वसतस्तस्य रामस्य वसतस्तस्य रामस्य वसतस्तस्य रामस्य वने वनचरैः सह वने वनचरैः सह वने वनचरैः सह ऋषयोऽभ्यागमन् सर्वे ऋषयोऽभ्यागमन् सर्वे ऋषयोऽभ्यागमन् सर्वे वधायासुररक्षसां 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 सतेषां प्रतिशुश्राव सतेषां प्रतिशुश्राव सतेषां प्रतिशुश्राव राक्षसानां तथा वने राक्षसानां तथा वने राक्षसानां तथा वने प्रतिज्ञातश्च रामेण प्रतिज्ञातश्च रामेण प्रतिज्ञातश्च रामेण वधः संयति रक्षसां वधः संयति रक्षसां वधः संयति रक्षसां ऋषीणाम् अग्निकल्पानां ऋषीणाम् अग्निकल्पानां ऋषीणाम् अग्निकल्पानां दण्डकारण्यवासिनां दण्डकारण्यवासिनां दण्डकारण्यवासिनां